எவ்ரிவன். நம்ம சேனலை சப்ஸ்கிரைப் பண்ணி பெல் ஐகானை கிளிக் பண்ணுங்க. ஆல்ன்ற ஆப்ஷனை செட் பண்ணிக்கோங்க. அப்பதான் நாங்க போடுற வீடியோஸ் நோட்டிஃபிகேஷன்ல வரும். शूतस्फटिक संगाशं पूर्णा सन्दीरनिबानं कडियन्यस्तकरत्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। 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 शूतस्फटिक संगाशं पूर्णा सन्दीरनिबानं कडियन्यस्तकरत्वन्द्वं श्रीमुष्णेशं नमाम्यहम्।
शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्।
शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्।
शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्।
शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्।
शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्।
शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्।
शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्।
शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्।
शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्।
शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्।
शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्दीरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्।
शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। शूतस्फटिकसङ्गाशम्पूर्णा सन्धिरनिबानं कडियन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्।